श्री नृसिंहद्वात्रिंशद्बीजमाला स्तोत्रम्। उद्गीताढ्यं महाभीमं त्रिनेत्रं चोग्रविग्रहम् उज्ज्वलन्तं श्रियाजुष्टं श्रीं क्षौं ह्रीं नृहरिं भजे। ग्रन्थान्तवेद्यं देवेशं गगनाश्रयविग्रहं गर्जनात्रस्तविश्वाण्डं श्रीं क्षौं ह्रीं नृहरिं भजे। वीतिहोत्रेक्षणं वीरं विपक्षक्षयदीक्षितं विश्वम्भरं विरूपाक्षं श्रीं क्षौं ह्रीं नृहरिं भजे। रङ्गनाथं दयानाथं दीनबन्धुं जगद्गुरुं रणकोलाहलं धीरं श्रीं क्षौं ह्रीं नृहरिं भजे। मन्त्रराजसनारूढं मार्ताण्डोज्ज्वलतेजसं मणिरत्नकिरीटाढ्यं श्रीं क्षौं ह्रीं नृहरिं भजे। हाहाहुह्वादिगन्धर्वैः स्तूयमानपदाम्बुजम् उग्ररूपधरं देवं श्रीं क्षौं ह्रीं नृहरिं भजे। विधिवेदप्रदं वीरं विघ्ननाशं रमापतिं वज्रखड्गधरं धीरं श्रीं क्षौं ह्रीं नृहरिं भजे। विष्णुशब्ददलस्तम्भं दुष्टराक्षसनाशनं दुर्निरीक्षं दुरादर्शं श्रीं क्षौं ह्रीं नृहरिं भजे। ज्वलत्पावकसङ्काशं ज्वालामालामुखाम्बुजं दारिद्र्यनाशनं श्रीतं श्रीं क्षौं ह्रीं नृहरिं भजे। लं बीजं देवतानाथं दीर्घवृत्तमहाभुजं लक्ष्मालिङ्गितवक्षस्कं श्रीं क्षौं ह्रीं नृहरिं भजे। तन्त्रीभुजजगत्कृत्स्नं धर्मवैकुण्ठनायकं मन्त्रजापकसान्निध्यं श्रीं क्षौं ह्रीं नृहरिं भजे। सर्वाण्डकोशमालाढ्यं सर्वाण्डान्तरवासिनम् अष्टास्यकण्ठभेरण्डं श्रीं क्षौं ह्रीं नृहरिं भजे। तोमराङ्कुशवज्राणां समद्रंष्ट्रैर्मुखैर्स्थितं शत्रुक्षयकरं व्याघ्रं श्रीं क्षौं ह्रीं नृहरिं भजे। मुनिमानससञ्चारं भुक्तिमुक्तिफलप्रदं हयास्यं ज्ञानदातारं श्रीं क्षौं ह्रीं नृहरिं भजे। कं शब्दकङ्कणोपेतं कमलायतलोचनं सर्वैश्वर्यप्रदं क्रूडं श्रीं क्षौं ह्रीं नृहरिं भजे। नृलोकरक्षणपरं भूतोच्चाटनतत्परम् आञ्जनेयमुखं वीरं श्रीं क्षौं ह्रीं नृहरिं भजे। सितवर्णं दीर्घनासं नागाभरणभूषितं गरुडास्यं महाधीरं श्रीं क्षौं ह्रीं नृहरिं भजे। हं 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 शब्दसहितं मानवाराधनोत्सुकं भल्लूकवक्त्रं भीतिघ्नं श्रीं क्षौं ह्रीं नृहरिं भजे। भीमाक्षनासिकोपेतं वेदग्रहणतत्परं धरणीद्रुतमुत्सङ्गं श्रीं क्षौं ह्रीं नृहरिं भजे। षड्वक्त्रपूजिताङ्घ्रब्जं दृष्टकोद्धृतमण्डलं कोमलाङ्गं महासत्त्वं श्रीं क्षौं ह्रीं नृहरिं भजे। नम्कारकिङ्किणीजालं ज्ञानमूर्तिं धरापतिं वराहाङ्गं मुदाराङ्गं श्रीं क्षौं ह्रीं नृहरिं भजे। भयज्ञं सर्वभूतानां प्रह्लादाभीष्टदायिनं नृसिंहस्तम्भस्तम्भोध्यं श्रीं क्षौं ह्रीं नृहरिं भजे। द्रव्ययाञ्चापरं विप्रं बलिमानमुषं हरिं वामनं रूपमास्थाय श्रीं क्षौं ह्रीं नृहरिं भजे। मृत्युरूपं क्षत्रियाणां मुग्धस्निग्धमुखाम्बुजं जामदग्न्यं परं देवं श्रीं क्षौं ह्रीं नृहरिं भजे। द्युं शब्दयुक्तकोदण्डं दुष्टरावणमर्दनं रामं कमलपत्राक्षं श्रीं क्षौं ह्रीं नृहरिं भजे।
मृदङ्गगीतप्रणवश्रवणासक्तमानसं बलरामं हलधरं श्रीं क्षौं ह्रीं नृहरिं भजे। द्युं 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 वेणुनादं ब्रह्मरुद्रादिसेवितं यशोदातनयं कृष्णं श्रीं क्षौं ह्रीं नृहरिं भजे। नलिनाक्षम् अग्निरूपं म्लेच्छनाशनतत्परं ज्वालामालापुरीताङ्गं श्रीं क्षौं ह्रीं नृहरिं भजे। मानायकं महासत्त्वं ममाभीष्टप्रदायकं मद्रक्षणपरं शान्तं श्रीं क्षौं ह्रीं नृहरिं भजे। मृत्युटङ्कारसंयुक्तं शाङ्ग्यधन्वानमीश्वरं सद्वस्त्राभरणोपेतं श्रीं क्षौं ह्रीं नृहरिं भजे। यन्नामस्मरणान् सर्वभूतवेतालराक्षसाः शत्रवः प्रलयं यान्ति श्रीं क्षौं ह्रीं नृहरिं भजे। हं बीजनादं सर्वेशं शरणं वरयाम्यहम् उपायभूतं लक्ष्मीशं श्रीं क्षौं ह्रीं नृहरिं भजे। फलश्रुतिः भरद्वाजकृतं स्तोत्रं मन्त्रजार्णवसम्भवं सकृत्पठनमात्रेण सर्वदुःखविनाशनं राजवश्यं जगद्वश्यं सर्ववश्यं भवेद्ध्रुवं भूतप्रेतपिशाचादिव्याधिदुर्भिक्षतस्कराः दूरादेवा प्रणश्यन्ति सत्यं सत्यं न संशयः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वार्थी सर्वमाप्नोति मोक्षार्थी मोक्षमाप्नुयात्। यं यं कामयते चित्तं तं तं प्राप्नोति निश्चयम् इति श्री भरद्वाजमुनिकृत श्री नृसिंहद्वात्रिंशद्बीजमाला स्तोत्रम्।